हर हर महादेव रीवा पोट्री जय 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 गोविंदा गोविंदा गुरु साक्षात् परम ब्रह्म तस्मै श्री गुरवे नमः। विजय सर्वविद्यानां दक्षिणामूर्तये नमः। शुक्लाम्बरधरं विष्णुं शशिवर्णं चतुर्भुजं पुरिदक्षयद्वारा तदेव लग्नं सुदिनं तदेव विद्याबलं देवबलं तदेव अद्य करिष्यमानस्य कर्मणः आदौ विघ्नेश्वरपूजां करिष्ये क्षदान्तरधोनिरस्य सकलीकृत्य सामान्यार्घ्यं संस्थाप्य गे चिमने जेवा गोदावरी सरस्वती अन्धद्वारान्तुराधर्षा नित्यपुष्टाङ्गरेशिनी पुष्पावदे प्रसोपदे फलिनीरफला उत अर्घजलयनां स्वाद्वानं पूजाद्रव्याणि हरिद्राबिम्बं च अस्त्रमन्त्रेण सम्प्रोक्ष्य याश्च देहस्तैषवः परात भगवो वप स्वस्ति न इन्द्रो वृद्धश्रवाः स्वस्ति नस्तार्क्ष्यो अरिष्ठनेमिः। ॐ शान्ति शान्ति शान्तिः। महागणपतिबिम्बं संस्थाप्य बिम्बमूले ॐ गाम् अनन्ताय नमः, ॐ गाम् ज्ञानाय नमः, ॐ गाम् ऐश्वर्याय नमः। पद्मस्योपरि ॐ ग्लां ग्लुं गणपतिमूर्तये नमः। पाशाङ्कुशधरं देवं ध्यायेत् सिद्धिविनायकम्। गणानां त्वा गणपतिं हवामहे कविं कवीनामुपमश्रवस्तवम्। ॐ ग्लां ग्लुं गणपतये नमः। आवाहनस्थापन दिग्बन्धन अवगुण्ठन महागणपतये नमः। पादयोः पाद्यं समर्पयामि। महागणपते नमः अर्घ्यं समर्पयामि। महेरणाय चक्षसे शतीरिव मातरः आपो जनयथा जनः। वस्त्रयज्ञोपवीताभरणात् अक्षतान् समर्पयामि। गन्धस्योपरि हरिद्रा कुङ्कुमं समर्पयामि। पुष्पमालां समर्पयामि। गां सुमुखाय नमः, गां कपिलाय नमः, गां लम्बोदराय नमः, गां विघ्नराजाय नमः, गां धूमकेतवे नमः, गां फालचन्द्राय नमः, गां वक्रतुण्डाय नमः, ॐ गां हेरम्बाय नमः। महागणपतये नमो नमः। जोजितं भजा महागणपतये नमः। दिव्यमङ्गलदीपं दर्शयामि। एकदन्ताय विघ्नविनाशिने शिवसुताय श्रीवरदमूर्तये नमो नमः। आचमनीं समर्पयामि, रक्षां धारयामि। जय श्रीविष्ठानक्षत्रे कुम्भराशौ जातस्य जयकुमारनामधेयस्य कौण्डिन्यगोत्रोद्भवस्य उत्तराषाढानक्षत्रे धनुर्राशौ जातस्य
कल्याणरामशर्मणः अश्विनीनक्षत्रे मेषराशौ जातायाः शोभना वेङ्कटरामन्नाम्न्याः उत्तरपुरोष्ठपदानक्षत्रे मीनराशौ जातस्य वेङ्कटरमणशर्मणः पूर्वफल्गुनीनक्षत्रे सिंहराशौ जातायाः कल्याणी राजरामन्नाम्न्याः राथितरगोत्रोद्भवस्य चित्रानक्षत्रे तुलाराशौ जातस्य सूर्यनारायणस्कन्दरमणशर्मणः अपवर्णीनक्षत्रे मेषराशौ जातायाः सङ्गीतारमणानाम्न्याः स्वातिनक्षत्रे तुलाराशौ जातायाः विभारमणानाम्न्याः स्वातिनक्षत्रे तुलाराशौ जातस्य सूर्यनारायणशर्मणः श्रविष्ठानक्षत्रे मकरराशौ जातायाः मीनाक्षी सूर्यनारायणनाम्न्याः उत्तरप्रोष्ठपदानक्षत्रे मीनराशौ जातस्य श्रीकण्ठेश्वरशर्मणः स्वातिनक्षत्रे तुलाराशौ जातायाः विभारमणानाम्न्याः कश्यपगोत्रोद्भवस्य रोहिणीनक्षत्रे वृषभराशौ जातस्य महादेवशर्मणः रोहिणीनक्षत्रे वृषभराशौ जातायाः धृतिलक्ष्मीनाम्न्याः पुष्यनक्षत्रे कर्कटकराशौ जातायाः लक्ष्मीमहादेवनाम्न्याः श्रविष्ठानक्षत्रे मकरराशौ जातस्य सूर्यनारायणशर्मणः भरद्वाजगोत्रोद्भवस्य मूलनक्षत्रे धनुर्राशौ जातस्य नटराजशर्मणः कौशिकगोत्रोद्भवस्य उत्तरप्रोष्ठपदानक्षत्रे मीनराशौ जातस्य वेङ्कटरमणशर्मणः ज्येष्ठानक्षत्रे वृश्चिकराशौ जातस्य सोमस्कन्दशर्मणः ज्येष्ठानक्षत्रे वृश्चिकराशौ जातायाः जयलक्ष्मीनाम्न्याः विशाखानक्षत्रे वृश्चिकराशौ जातस्य स्वामिनाथशर्मणः मौद्गल्य विशाखानक्षत्रे वृश्चिकराशौ जातायाः मीनाक्षीनाम्न्याः श्रीवत्सगोत्रोद्भवस्य चित्रानक्षत्रे कन्याराशौ जातायाः चन्द्रानाम्न्याः शिवगोत्रोद्भवस्य मृगशिरोनक्षत्रे वृषभराशौ जातस्य विनोदनामधेयस्य ज्येष्ठानक्षत्रे वृश्चिकराशौ जातस्य साई यज्ञेश नामधेयस्य शतभिषङ्नक्षत्रे कुम्भराशौ जातस्य साई शर्वेश नामधेयस्य हस्तानक्षत्रे कन्याराशौ जातायाः श्रीमती सुब्रह्मण्यन्नाम्न्याः अनुराधानक्षत्रे वृश्चिकराशौ जातायाः कलैवाणी शङ्करनाम्न्याः कश्यपगोत्रोद्भवस्य अश्विनीनक्षत्रे मेषराशौ जातस्य कृष्णमूर्तिशर्मणः स्वातिनक्षत्रे तुलाराशौ जातस्य ललिता लक्ष्मीनाम्न्याः श्रवणनक्षत्रे आर्द्रानक्षत्रे मिथुनराशौ जातायाः बालाम्बाळ्नाम्न्याः चित्रानक्षत्रे कन्याराशौ जातस्य कृष्णमूर्तिशर्मणः मूलनक्षत्रे धनुर्राशौ जातस्य साई मृणालिनीनाम्न्याः शिवगोत्रोद्भवस्य जन्मनक्षत्रे जन्मराशौ जातायाः भवानी अम्माळ्नाम्न्याः शिवगोत्रोद्भवस्य जन्मनक्षत्रे जन्मराशौ जातायाः आरतीनाम्न्याः शिवगोत्रोद्भवस्य रोहिणीनक्षत्रे वृषभराशौ जातस्य मोहनराजनामधेयस्य रेवतीनक्षत्रे मीनराशौ जातायाः चन्द्रिका परशुरामन्नाम्न्याः उत्तरप्रोष्ठपदानक्षत्रे मीनराशौ जातायाः कुमारी सङ्गवीनाम्न्याः कृत्तिकानक्षत्रे वृषभराशौ जातस्य कार्तिकनामधेयस्य अपवर्णीनक्षत्रे मेषराशौ जातस्य लोकचन्द्रनामधेयस्य कौण्डिन्यगोत्रोद्भवस्य उत्तराषाढानक्षत्रे मकरराशौ जातस्य मोहन अय्यर्शर्मणः स्वातिनक्षत्रे तुलाराशौ जातायाः प्रेमा अय्यर्नाम्न्याः रोहिणीनक्षत्रे वृषभराशौ जातायाः पूजानाम्न्याः आश्लेषानक्षत्रे कर्कटकराशौ जातायाः रेबक्कानाम्न्याः उत्तरफल्गुनीनक्षत्रे कन्याराशौ जातस्य विघ्नेश्वरशर्मणः एतेषां सर्वेषां सहकुटुम्बानाम् आद्यं त्रिवर्ति संयुक्तं मुनिना योजनीया स्वहा आत्मनियं समर्पयामि हे वाचस्थाय धीमहि तन्नो वरुणः प्रचोदयात् निरागं सर्वयामि रक्षां धारयामि आयतनवान् भरी पर्जन्यस्य आयतनं वेद आपो वै पर्जन्यस्य आयतनम् एवं वेद आयतनवान् भवति अम्भस्य पारे भुवनस्य मध्ये नागस्य पृष्ठे महतो महीयान् शुक्रेण ज्योतिगुंसिषमनुप्रविष्टः प्रजापतिश्चरति गर्भे अन्तः यस्मिन्निदगुं सञ्चवितैति सर्वै यस्मिन् देवा अधिविश्वे निषेदुः तदेव भूतं ततु भव्यमा इदं तदक्षरे परमे व्योमन् येनावृतं कञ्च दिवं महीं च येनादित्यस्तपति तेजसा भ्राजसा च यमन्तः समुद्रे कवयो वयन्ति यदक्षरे परमे प्रजाः
यतः प्रसूता जगतः प्रसूतीतो येन जीवान्यसर्ज भूम्या इष्टापूर्तं बहुधा जातं जायमानं विश्वं बिभर्ति भुवनस्य नाभिः कलामुहूर्ताः काष्ठाश्चाहोरात्राश्च सर्वशः तद्वोचे अमृतन्नु विद्वान् गन्धर्वो नाम निहितं गुहासु तत्पुरुषाय विद्महे चक्रतुण्डाय धीमहि तन्नो दन्तिः प्रचोदयात् तत्पुरुषाय विद्महे महासेनाय धीमहि तन्नः षण्मुखः प्रचोदयात् तन्नो विष्णुः प्रचोदयात् वज्रणखाय विद्महे तीक्ष्णदग्गिष्ठाय धीमहि मृत्तिके ब्रह्मदत्तासि काश्यपेनाभिमन्त्रिता मृत्तिके देहि मे पुष्टे त्वयि सर्वं प्रतिष्ठितम् तेन पवित्रेण शुद्धेन भूता इति पाप्मागमरादिन्तरेम हिरण्यशृङ्गं वरुणं प्रपद्ये तीर्थं मे देहि याचितः नागस्य पृष्ठमारुह्य गच्छेत् ब्रह्मतलोकताम् अकार्यकार्यवकीर्णेस्तेनो भ्रूणः गुरुकल्पगः प्रद्योषिकमीड्योद्धरेषुर्नाथहोतानव्यष्टच्छि स्वाहा नमो देवेभ्यः सुधा पितृभ्यो भूर्भुवस्सुवर्महरो पाहिनो अग्नयेकया आह्यतद्वितीयया आह्योर्जन्तृतीयया पाहि गीर्भिष्टदशभिर्वसो स्वाहा यशिष्यन्तथा वृषभो विष्टरोपश्छन्दोभिश्चन्दायस्याविवेश सचागुंभिक्यः पुरो वाचामनिचरित्रो ज्येष्ठयेन्द्रियाय स्थिभ्यो देवेभ्यः पितृभ्यो भूर्भुवस्सुवर्षद्धो सर्वो ब्रह्मणे धारणं मे अश्रुनिराकरणं धारयिता भूयादकर्णयो समाज्यो कृतन्तवः श्रुतन्तवः शान्तन्तवशान्तन्तबोधमस्तवश्रमस्तबोधानन्दबो यज्ञस्तबो भूर्भुवस्सुवर्षद्धेतर्तवः यथा वृक्षस्य सम्पुष्टितस्य दूरात् गन्धो वान्येव पुण्यस्य कर्मणो दूरात् गन्धो वा नेताचिदारान् अस्येवैतावभग्रामे यद्युवे युवे यस्यामि कर्तं वदिष्यामि श्री भूमिलीला समेत महाविष्णवे नमः। स्नपयामि स्नानानन्तरमाचमनीयं समर्पयामि। दिव्याम्बरधरानन्तनरकार्णवधारण वस्त्रङ्ग्रहाण देवेश त्रैलोक्यव्यापकप्रभो श्री भूमिलीला समेत महाविष्णवे नमः। वस्त्रं समर्पयामि। दामोदर नमस्ते स्तुत्राहि मां भवसागरात् ब्रह्मसूत्रं सोत्तरीजं ग्रहाण पुरुषोत्तम श्री भूमिलीला समेत महाविष्णवे नमः। उपवीतं समर्पयामि। श्रीगन्धं चन्दनैर्मिश्रं कर्पूरागरुसंयुतं कस्तूरिकादिसंयुक्तं गन्धादिसुमनोहरं श्री भूमिलीला समेत महाविष्णवे नमः। गन्धं समर्पयामि। गन्धस्योपरि हरिद्रा कुङ्कुमं समर्पयामि। अक्षतान् धवलान् दिव्यान् शालीयान् तण्डुलान् शुभान् अक्षतार्थप्रदास्यामि गृह्यतां मधुसूदन श्री भूमिलीला समेत महाविष्णवे नमः। अक्षतान् समर्पयामि। सप्रतसभां मे गोपाय तद्भ्यासभासदः तानिन्द्रियागतः कुरु सर्वमायुरुपासताम् अहे बुद्धिदमन्त्रं मे गोपाय यमृषजस्त्रजिविदा विदुः ऋचः सामा निजजोगुंसि सा हि श्रीरमृता सताम् ब्रह्मणो वेद अमृतेनामृतां पुरीं तस्मै ब्रह्म च ब्रह्मा च आयुक्कीर्तिं प्रजां ददुः। ॐ विष्णोर्नुकं वीर्याणि प्रवोचं यः पार्थिवानि विवमेरजागुंसिजो अस्कभाजदुत्तरगुंसदस्तं विजक्
नस्त्रेधोरुगायः यज्ज्योतिः सर्वलोकानां तेजसां देव उत्तमम् आत्मज्योतिः परं धाम नीराजनमिदं प्रभो श्रीभूमिनीलासमेतमहाविष्णवे नमः कर्पूरनीराजनं दर्शयामि आचमनीयं समर्पयामि बृहत्सामक्षत्रवद्वृद्धवृष्णयं दृष्टुभोजशुभितमुग्रवीरं पञ्चदशेन मध्यमिदं वातेन सकरेण रक्षान् धारयामि श्रीभूमिनीलासमेत महाविष्णुस्वामिकी बदरीनारायणस्वामिकी श्रीबदरीनारायणस्वरूपस्य ब्राह्मणस्य इदमासनं गन्धादिसकलाराधनैस्वर्चितं हिरण्यगर्भगर्भस्थं हेमबीजं विभावसोः अनन्तपुण्यफलदम् अतः शान्तिं प्रदच्छ मे रमेशः प्रतिगृह्णाति रमेशो वै ददाति च रमेशस्तारको देवाभ्यां रमेशाय नमो नमः इदम् उपायनं सदक्षिणाकं महाविष्णुपूजां साद्गुण्यं कामयमानः तुभ्यमहं सम्प्रददे यस्य स्मृत्या च नामोक्त्या तपः पूजा क्रियादिषु न्यूनं सम्पूर्णतां याति सद्यो वन्दे तमच्युतम् अनया पूजया श्रीभूमिनीलासमेत महाविष्णुः प्रीयतां श्रीबदरीनारायणः प्रीयताम् ॐ तत्सत् ब्रह्मार्पणमस्तु अनन्तरायाय सर्वस्तोमोतिरात्र उत्तममहर्भवति सर्वस्याप्त्यै सर्वस्य जित्यै सर्वमेव तेना सर्वं जयति ऋणाय विद्महे वासुदेवाय धीमहि तन्नो विष्णुः प्रचोदयात् गोविंद गोविंद जय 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 गुरुदेवो महेश्वरः साक्षात् परं ब्रह्म तस्मै श्री गुरवे नमः भगवनारप्रजजाधने नत्यागे नीके मृदुत्वमानशो पदेन नागन्निहितं गुहायां विभाजदेहद्रयोपशन्ति वीरानवैज्ञानिकनिश्चितात्मा सन्न्यासयोगाध्ययनसतुर्गुणाः ते ब्रह्मणवचेतपरान्तकाले परापदा परिमुच्यन्ते सर्वे विवाहं परमेश्वभूतं यत्पुण्डरीकं पुरमध्यजग्रस्तं तद्वाभिदग्रनिगणविशोकस्तस्त्रीयदन्तस्तदुपासितव्यं लोके जातोत्सरः प्रोक्तो वेदान्तेन प्रतिष्ठितः तस्य प्रतिष्ठितः महेश्वरः ओंकारानंद ब्रह्मेन्द्र ओंकार तत्वदर्शिनम् अवधूतमन्ते ज्ञानदर्शनं गुरुधर्मानन्दाभ्यां नमो नमः ओम वनमाली गणेशांगी शंगी चक्री चनंदगी श्रीमान नारायण वासुदेवो वेदक्रतु Oh